श्रीमन्नारायणीयं दशकम् 86 साल्वादिवधः भारतयुद्धं च साल्वो वैष्मी विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानं विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पुरीम् अभ्यवांशीत् प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैः न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्दाः स च किल गदया शार्ङ्ग्यमभ्रंशयत्ते मायातातं व्यहिंसीत् अपि तव पुरतः तत्त्वयापि क्षणार्धं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीत् क्षिप्त्वा सौभं गदाचूर्णितम् उदकनिधौ मंशुसाल्वेऽपि चक्रे नोत्कृत्ते दन्तवक्त्रः प्रसवमभिपतन् अभ्यमुञ्चद्गदां ते कौमोदक्यहतोऽसौ अपि सुकृतनिधिः चैद्यवत्प्रापदैक्यं सर्वेषामेव पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः त्वय्यायाते तजाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्यायाज्ञसेन्याः सकरुणमकृता चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वां शजमुनिचकित द्रौपदी चिन्तितोत्त प्राप्तशाकान्नमश्नन् मुनिगणमकृता तृप्तिमन्तं वनान्ते युध्योद्योगेतमन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्थम् भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं शोभयित्वा गतो भूः जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुगाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वध्य कोऽत्र हन्ता तदिह वदभियं प्रोज्यमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपम् भक्तोत्तं सेत भीष्मे तव धरणिभर क्षेपकृत्यैकशक्ते नित्यं नित्यं विभिन्दत् ययुतसमधिकं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदादपागाः युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्यादत्तचक्र स्थगितरविमहाः प्रार्थयत् सिन्धुराजं नागास्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रेतत्रापि पार्थं किमिव न हि भवान्
पाण्डवानाम् अकार्षीत्। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूत शयकृदथ सुतं तत्पदे कल्पयित्वा यज्ञघ्नं वल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते। संसुप्तद्रौपदेय क्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समकृतविजयो मौलिरत्नं च जह्रे। उच्चित्यै पाण्डवानां पुनरपि च विशत् युक्तरागर्भमस्त्रे रक्षन्नङ्गुष्टमात्रः किल जठरमगा चक्रपाणिर्विभो त्वम्। धर्मौघं धर्मसूनो अभिदददखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्यात्ताश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। नारायण अखिलगुरो भगवान् नमस्ते।